जय गुरुजी। अथ श्री शिव महापुराणे सप्तम्या वायवीय संहिता उत्तर भाग अथ द्वात्रिंशोऽध्यायः। उपमन्यु उवाच एतत्ते कथितं कृष्ण कर्मेहामुत्रसिद्धिदं क्रियातपोजपद्यानमुच्यमयं परम् अथ वक्ष्यामि शैवानां हैव फलदं नृणां पूजा होम जपध्यान तपोदानमयं महत् तत्र संसाधयेत् पूर्वं मन्त्रं मन्त्रार्थवित्तम दृष्टसिद्धिकरं कर्म नान्यथा फलदं यत् सिद्धमन्त्रोऽप्यदृष्टेन प्रबलेन तु केनचित् प्रतिबन्धफलं कर्म न कुर्यात् सहसा बुध तस्य तु प्रतिबन्धस्य कर्तुं शक्येह निष्कृति परीक्ष्य शकुनादैस्तदादौ निष्कृतिमाचरेत् योऽन्यथा कुरुते मोहात् कर्म हि कफलं नर न तेन फलभास्कस्थात्प्राप्युना चोपहास्यताम् अविश्रब्धो न कुर्वीत कर्मदुष्टफलं क्वचित् स खल्वश्रद्धान स्यान्नाश्रद्धफलं रुच्छति नापराधोऽस्ति देवस्य कर्मण्यपि तु निष्फले यथोक्तकारिणां पुंसां हि हैव फलदर्शनात् साधकः सिद्धमन्त्रश्च निरस्तप्रतिबन्धक विश्वस्तश्रद्धानश्च कुर्वन्नाप्नोति तत्फलम् अथवा तत्फलावाप्ये ब्रह्मचर्यरतो भवेत् रात्रौ हविष्यमश्रीयात् पास्यसं वा फलानि वा हिंसादियन्निषिद्धं स्यान्न कुर्यान्मनसापि तत् सदा लिप्तांग सुवेशश्च शुचिर्भवेत् हत्यमाचारवान् भूत्वा स्वानुकूले शुभे हनि पूर्वोक्तलक्षणे देशे पुष्पदामाद्यलङ्कृते आलिप्य शकृता भूमिं हस्तमानावरां यथा विलिखेत्मले भद्रे दीप्यमानं स्वतेजसा तत्पजाम्बूनदमयं पत्रं सकेसरं मध्ये कर्णिकया युक्तं सर्वरत्नैरलङ्कृतं स्वाकारसदृशेनैव नालेन च समन्वितं तादृशे स्वर्णनिर्माणे कन्दे सम्यग् विधानत तत्राणीमादिकं सर्वं संकल्प्य मनसा पुनः रत्नजं वाथ सौवर्णं स्फाटिकं वा सलक्षणं लिङ्गं सवैदिकं चैव स्थापयित्वा विधानत तत्र वाह्य यजे देवं साम्बं सगणमव्ययं तत्र माहेश्वरी कल्प्या मूर्तिमतः प्रभो चतुर्भुजा चतुर्वक्त्रा सर्वाभरणभूषिता शार्दूलचर्मवसना किञ्चिदिह सितान्नना वरदाभयहस्ता च मृगटङ्कधरा तथा अथवाष्टभुजा चिन्त्या चिन्तकस्य यथा रुचि तदा त्रिशूलपरशुङ्खं वज्राणि दक्षिणे कामे पाशाङ्कुशो तद्वत् खेट्टं नागं च बिभ्रति बालार्कसदृशप्रख्या प्रतिवक्त्रं त्रिलोचना तस्य पूर्वमुखं सौम्यं स्वाकारसदशप्रभं दक्षिणं नीलजीमूत सदृशं घोरदर्शनम् उत्तरं विद्रुमप्रख्यं नीलालकविभूषितं पश्चिमं पूर्णचन्द्राभं सौम्यमिन्दुकलाधरं तदङ्कमण्डलारूढा शक्तिर्माहेश्वरी परा महालक्ष्मीरिति ख्याता श्यामा सर्वमनोहरा
मूर्तिं कृत्वैवमाकारां सकलीकृत्य च क्रमात् मूर्तिमन्तमथावाह्य यजेत् परमकारणं स्नानार्थे कल्पयेत् तत्र पञ्चगव्यं तु कापिलं पञ्चमृतं च पूर्णानि ब्रीजानि च विशेषतः पुरस्तान्मङ्गलं कृत्वा रत्नचूर्णादं कृतं कर्णिकायां प्रविन्यस्येत् दिशानकलशं पुनः सद्यादिकलशान् पश्चात् परितस्तस्य कल्पयेत् ततो विद्येशकला कलशानष्टो पूर्वादिवत् क्रमात् तीर्थाम्बुपूरितान् कृत्वा सूत्रेणावेश्य वेष्टय पूर्ववत् पुण्यद्रव्याणि निक्षिप्य समन्त्रं सविधानकं दुकूलादेन वस्त्रेण समाच्छाद्य समन्तत सर्वत्र मन्त्रं विन्यस्य तत्तन्मन्त्रपुरःसरं स्नानकाले तु सम्प्रास्ते सर्वमङ्गलनिस्वने पञ्चगव्यादिभिश्चैव स्नापयेत् परमेश्वरं ततः कुशोदकादानि स्वर्णरत्नोदकान्यपि गन्धपुष्पादिसिद्धानि मन्त्रसिद्धानि च क्रमात् उद्वत्योद्वत्य मन्त्रेण तैस्ते स्नाप्य महेश्वरं गन्धपुष्पादिदीपैश्च पूजाकर्म समाचरेत् पलावरस्यादालेप एकादश फलोत्तर सुवर्णरत्नपुष्पाणि शुभानि सुरभीणि च नीलोत्पलाद्युत्पलानि बिल्वपत्राण्यनेकश कमलानि च रत्नाग्नि श्वेतान्यपि च शम्भवे कृष्णागुरुदवोधूप सकर्पूराज्यगुकुलु कपिलाधृतसंसिद्ध्वा दीपाकर्पूरवर्तिजा पञ्चब्रह्मषडङ्गानि पूज्यान्या वर्णानि च नैवेद्यपयसा सिद्ध सगुणाज्यो महाचरु पाटलोत्पलद्याते पानीयं च सुगन्धितं पञ्चसौगन्धिकोपेतं ताम्बूलं च सुसंस्कृतं सुवर्णरत्नसिद्धानि भूषणानि विशेषतः वासांसि च विचित्राणि सूक्ष्माणि च नवानि च दर्शनीयानि देयानि गानवाद्यादिभिः सह जपश्च मूलमन्त्रस्य लक्षः परमसङ्ख्यया एकावरा त्रितरा च पूजाफलवशाहिद दशसङ्ख्ययावरो होम प्रतिद्रव्यं शतोत्तर घोररूप शिवश्चिन्त्यो मारणोच्चाटनादिषु शिवलिङ्गे शिवाग्नौ च ह्यन्यासु प्रतिमासु च चिन्त्य सौम्यतनुशम्भु कार्ये शान्तिकपौष्टिके आयसो सुक्रुवो कार्यो मारयादिषु कर्मसु तदन्यत्र तु सौवर्णा शान्तिकार्येषु कृत्स्नश दुर्वया द्रुतगोक्षीर मिश्रया मधुना तथा चरुणा सद्रुतेनैव केवलं पयसापि वा जुहुयान्मृत्युविजये तिले रोगोपशान्तये धृतेन पयसा चैव कमलैवथि केवलै समृद्धिकामो जुयुयान्महादारिद्र्यशान्तये जातिपुष्पेण वश्यार्थे जुहुयात्स धृतेन तु धृतेन करवीरैश्च कुर्यादाकर्षणं द्विज तैलेनोच्चाटनं कुर्यात्स्तभ्यं न मधुना पुनः स्तम्भनं सर्षपेनापि लशूनेन तु पातनं ताङ्नं रुधिरेण स्यात्खरस्योष्ट्रस्थचोभयो मारणोच्चाटने कुर्यात् द्रोहि बीजैस्तिलान्विते
विद्वेषणं च तैलेन कुर्याल्लाङ्गलकस्य तु बन्धनं रोहि विजेन सेनास्तम्भनमेव च रक्तसर्षपसन्मिश्रे होमद्रव्यैरशेषत हस्तयन्त्रो द्रवैस्तैलें जुहुयादाभिचारिके कटुकी संयुक्ते कार्पासास्थिभिरेव च सर्षपैस्तैलसम्मिश्रे जुहुयादिभिचारिके ज्वरोपशान्तिदं क्षीरं सौभाग्यफलदं तथा सर्वसिद्धिकरो होम क्षोद्राज्यदधिभिर्युते क्षीणेन तण्डुलैश्चैव चरुणा केवलेन वा शान्तिकं पौष्टिकं वापि सप्तभिः समिदादिभिः द्रव्यैर्विशेषतो होमे वैश्यमाकर्षणं तथा वश्यमाकर्षणं चैव श्रीपदं च विशेषत बिल्वपत्रेस्तु हवनं शस्त्रोर्विजयदं तथा समिधशान्तिकार्येषु पालाशखदिरान्दिका करवीरार्कजाक्रोर्ये कष्टकिन्यश्च विग्रहे प्रशान्तशान्तिकं कुर्यात् पौष्टिकं च विशेषत निद्रुणकृतचित्तस्तु प्रकुर्यादाभिचारिकम् अतीव दुःखस्थायाम् अतीव दूरवस्थायां प्रतीकारान्तरं न चेत् आततायिनमुद्दिश्य प्रकुर्यादाभिचारिकं स्वराष्ट्रपतिमुद्दिश्य न कुर्यादाभिचारिकं यद्यास्तिकं सुधर्मिष्ठो मान्यो वा योऽपि कोऽपि वा तमुद्दिश्यापि न कुर्यात् तथा हि न मप्युत मनसा कर्मणा वाचा योऽपि कोऽपि शिवाश्रित स्वराष्ट्रपतिमुद्दिश्य शिवाश्रितमथापि वा कृत्वा विचारिकं कर्म सद्यो विनिपतेन्तर स्वराष्ट्रपालकं तस्मात् शिवभक्तं च कञ्चन न हिंस्यादभिचारार् धैर्यदिच्छेत् सुखमान्मत अन्यं कमपि चोद्दिश्य कृत्वा वैमारणादिकं पश्चात्तापेन संयुक्त प्रायश्चित्तं समाचरेत् बाणलिङ्गेऽपि वा कुर्यान् निर्धनो धनवानपि स्वयंभूतेऽथवा लिङ्गे आर्षके वैदिकेऽपि वा अभावे हेमरत्नानां शक्तौ च तदर्जने मनसैवाचरेदेत दद्रव्यैर्वा प्रतिरूपके कचिदंशे तु शक्तः क्वचिदंशके सोऽपि शक्त्यनुसारेण कुर्वं श्वेतफलमृच्छति कर्मण्यनुष्ठितेऽप्यस्मिन् फलं यत्र न दृश्यते द्विस्त्रिवां वर्तये तत्र सर्वथा दृश्यते फलं पूजोपयुक्तं यद् द्रव्यं हेमरत्नादनुत्तमं तत्सर्वं गुरवे दद्यात् दक्षिणां च ततः पृथक् स चैन्नेच्छति तत्सर्वं शिवाय विनिवेदयेत् अथवा शिवभक्तेभ्यो नान्येभ्यस्तु प्रदीयते यः स्वयं साधयेच्छ तत्या गुर्वादिनिरपेक्षया सोऽप्येवमाचरेदत्र न गृह्याद्वा न वा स्वयं गृह्णाति यो लोभात् पूजां द्रव्यमुत्तमं काङ्क्षितं न लभेन्मूढो नात्र फार्या विचारणा अर्चितं यत्तु तल्लिङ्गं गृहीयाद्या न वा स्वयं गृहीयाद्यदि तन्नित्यं स्वयं वान्योऽपि वार्चयेत् यथोक्तमेव कर्मेत
दच्चारेद्यो न पायत फलं व्यभिचरेन्नैव मिथ्यतः किं प्ररोचकं तथाप्युदेशतो वक्ष्ये कर्मण सिद्धिमुत्तमाम् अपि शत्रुभिराक्रान्तो व्याधिभिर्वाप्यनेकश मृत्योरास्य गतश्चापि मुच्यते निरपायत राजायतेति कृपणो रिक्तवैश्रवणायते कामायते विरूपोऽपि वृद्धोऽपि तरुणायते शत्रुर्मित्रायते सद्यो विरोधी किङ्करायते विषायते यदमृतं विषमप्यमृतायते स्थलायते समुद्रोऽपि स्थलमप्यर्णवायते महीधरायते श्वभ्रं स च स्वभ्रायते गिरि पद्माकरायते वहि सरो वैश्वानरायते विनायते यद्युदानं तदुदानायते वनं सिंहायते मृग क्षुद्र सिंह क्रीडा मृगायते स्त्रियोभिसारिकायन्ते लक्ष्मीषु चरितायते स्वैरप्रश्यायते वाणी कीर्तिस्तु गणिकायते स्वैराचारायते मेघा वज्रसूचीयते मनः महावातायते शक्तिर्बलं मत्तगजायते स्तम्भायते समुद्योगे शत्रुपक्षस्थिता क्रिया शत्रुपक्षायते ऋणां सर्व एव सुहज्जन शत्रवः कुर्णपायन्ते जीवन्तोऽपि सबान्धवा अपन्नीपो गतारिष्ठ स्वयं स्खल्वमृतायते रसायनायते नित्यं पथ्यमपि सेवितम् अनिशं क्रियमाणापि रतिस्त्वभिनवायते अनागतादिकं सर्वं करस्थामलकायते यादृच्छिकफलान्यन्ते सिन्धयोप्यणिमादय बहूनात्र किमुक्तेन सर्वकामार्थसिद्धिषु अस्मिन् कर्मणि निवृत्ते त्वनवाप्यं न विद्यते। इति श्री शिवमहापुराणे सप्तम्यां वायवीयसंहितायाम् उत्तरभागे ऐहिकसिद्धिकर्मवर्णनं नाम 32 अध्यायः। जय गुरुजी।